अध्यापकाः प्रियं छात्रवृन्दः आद्य अहं संस्कृतभाषायाः महत्त्वं विषये किञ्चित् वक्तुं कामये। वयं जानीमः यत् संस्कृतभाषा सर्वासां भारतीयभाषाणां जननी वर्तते। अथ च संसारे याः भाषाः सन्ति तासु सा प्राचीनतमा भाषा। अस्याः भाषायाः अनेकविधं वैशिष्ट्यम् अस्ति। अत्र उदाहरणरूपे किञ्चित् वैशिष्ट्यं प्रदर्शयामि। संसारस्य समस्तेषु पुस्तकालयेषु प्राचीनतमः ग्रन्थः वर्तते ऋग्वेदः। अयं संस्कृतभाषायाः एव ग्रन्थः। एवं संसारस्य प्रथमं पुस्तकम् अपि संस्कृतस्य एव वर्तते। आचार्येण पाणिनिना विरचितम् अष्टाध्यायी नाम्ना प्रसिद्धं संस्कृतव्याकरणं सर्वोत्तमा कृतिः वर्तते। संस्कृतभाषायां महाभारतनाम्ना प्रसिद्धः एकः ग्रन्थः वर्तते। सः लक्षश्लोकपरिमितः। रामायणनाम सुप्रसिद्धम् आदिकाव्यम् अस्ति। संस्कृतभाषायाः पञ्चतन्त्रनामकः ग्रन्थः प्रायः विश्वस्य सर्वासु भाषासु अनूदितः वर्तते। एतादृशं सौभाग्यम् अन्यस्याः कस्याचित् भाषायाः ग्रन्थेन अद्यावधि न प्राप्तम्। एवं संस्कृतस्य अनेकानि वैशिष्ट्यानि सन्ति अस्ति।